श्रीमन्नारायणीयं दशकं 89। रमा जाने जाने यदिह तव भक्तेषु विभो न सद्यः सम्पद्यस्तदिह मद कृत्वा दशमिनां प्रशान्तिं कृत्वैव प्रदिशसि ततः काममखिलं प्रशान्तेषु क्षिप्रं न खलु भवति येच्युतिकथा। सद्य प्रसाद ऋषितान् विधिशङ्करादीन् केचिद् विभो निजगुणानुगुणं भजन्तः भ्रष्टा भवन्ति बत कष्टमदीर्घदृष्ट्या स्पष्टं मृगासुर उदाहरणं किलास्मिन्। शकुनिजसतु नारद मेकदा त्वरितदोषमपृच्छ तदीश्वरं सचदिदेशगिरीशमुपासितुं न तु भवन्तमभन्तु मसातुषु। तपस्तप्त्वा घोरं सकलु कुपितः सप्तमदिने चिरश्चित्वा सद्य पुरहरमुपस्थाप्य पुरतः अतिक्षुद्रं रौद्रं शिरसि करधानेन निधनं जगन्नाथाद्वौरे भवति विमुखानां क्व शुभदी। मोक्तारं बन्धमुक्तो हरिणपतिरिव प्राद्रवत् सोतरुद्रं दैत्याद्भीत्या स्म देवो दिशि दिशि वलतो पृष्ठतो दत्तदृष्टिः। तूष्णीके सर्वलोके तव पदमधिरोष्यन्तमुद्वीक्ष्य शर्वं दूरादेवाग्रतस्त्वं पटुवटुवपुषा तस्तिषे दानवाय। भद्रं ते शाकुनेय भ्रमसि किमधुना त्वं पिशाचस्य वाचा सन्देहश्चेन्मदुक्तौ तव किमु न करोष्यङ्गुलीमङ्गमौलौ। इत्थं त्वद्वाक्यमूढः शिरसि कृतकरसोपतच्छिन्नपातं भ्रंशो ह्येवं परोपासितुरपि च गतिः शूलिनोऽपि त्वमेव। भृगुं किल सरस्वती निकटवासिनस्तापसास्त्रिमूर्तिषु समादिशन् अधिकसत्त्वतां वेदितुम् अयं पुनरनाधरात् अदितरुद्धरोषे विदौ हरेऽपि च जिहिंसिषौ गिरिजया धृते त्वामगात्। सुप्तं रमाङ्क भुवि पङ्कजलोचनं त्वां विप्रे विनिघ्नति पदेन मुदोतितस्त्वं सर्वं क्षमस्व मुनिवर्य भवेत् सदा मे त्वत्पादचिह्नमिह भूषण मिथ्यवादी। निश्चित्यते च सुदृढं त्वयि बद्धभावा सारस्वता मुनिवरा दधिरे विमोक्षं त्वामेव मच्युत पुनश्च्युतिदोषहीनं सत्वोच्चयैकतनुमेव वयं भजामः। जगत्सृष्ट्यादौ त्वां निगमनिवहैर्वन्दिभिरिव स्तुतं विष्णो सच्चित् परमरस निर्द्वैतवपुषं परात्मानं भूमन् पशुपवनिता भाग्यनिवहं परितापश्रान्त्यै पवनपुरवासिन् परिभजे। श्री हरे नमः। श्री పొన్ను గురువాయూరప్పనే శరణం. శ్రీ చోటానికరే భగవతి అమ్మయే శరణం. ఆనంద చిన్మయనే శరణం. నారాయణ అఖిల గురు భగవన్నమస్తే. సర్వత్ర గోవిందనామ సంకీర్తనం. గోవింద గోవింద.